प्रियप्रेक्षकाः, अत्र श्रीमदा व्यासव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः त्रयोविंशतितमश्लोकः अहमत्र पठामि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। अथ श्लोकस्य अस्य पदच्छेदः। न एनं छिन्दन्ति शस्त्राणि न एनं दहति पावकः न च एनं क्लेदयन्ति आवः न शोषयति मारुतः। अथ श्लोकस्य अन्वयः। शस्त्राणि एनं न छिन्दन्ति, पावकः एनं न दहति, आवः एनं न क्लेदयन्ति, मारुतः एनं न शोषयति च। अथ श्लोकस्य अस्य सारांशः। अवयवरहितमित्यतः एनमात्मानम् आयुधानि न छिन्दन्ति, अग्निना अपि अयं भस्मसात् कर्तुं न शक्यते। अवयवहीनमात्मानं जलमपि न द्रावयति, तथा वायुना अपि एषः शोषयितुं न शक्यते। धन्यवादः।